ॐ श्रीमद् आञ्जनेयाष्टोत्तरशतनामस्तोत्रम्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः, तत्त्वज्ञानप्रदः सेता देवी मुद्राप्रदायकः, अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः, सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः, परविद्यापरिहारः परशौर्यविनाशनः, परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः, सर्वग्रहविनाशी च भीमसेनसहायकृत्, सर्वदुःखहरः सर्वलोकचारी मनोजवः, पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान्, सर्वतन्त्रस्वरूपे च सर्वयन्त्रात्मकस्तथा, कपीश्वरो महाकायः सर्वरोगहरः प्रभुः, बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः, कपिसेनानायकश्च भविष्यच्चतुराननः, कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्, सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः, गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः, कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः, सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्, वानरः केसरीसुतः सीताशोकनिवारकः, अञ्जनागर्भसम्भूतो बालार्कसदृशाननः, विभीषणप्रियकरो दशग्रीवकुलान्तकः, लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः, चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः, अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः, लङ्किणीभञ्जनः श्रीमान् सिङ्गिकाप्राणभञ्जनः, गन्धमादनशैलस्थो लङ्कापुरविदाहकः, सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः, सुरार्चितो महातेजा रामचूडामणिप्रदः, कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः, कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः, रामसुग्रीवसन्धाता महारावणमर्दनः, स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः, चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः, सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः, कालनेमि प्रमथनो हरिमर्कटमर्कटः, दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत्, योगे रामकथालोलः सीतान्वेषणपण्डितः, वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः, इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः, पार्थध्वजाग्रसंवासे शरपञ्जरभेदकः, दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः, सीतासमेत श्रीराम भद्रपूजाधुरन्धरः, इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं, यः पठेत् शृणुयात् नित्यं
सर्वान् कामानवाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सेता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपे च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिङ्गिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत योगे रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासे शरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामानवाप्नुयात्। आञ्जनेयो महावीरो
हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सेता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपे च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्ध लम्बमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिङ्गिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगे रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासे शरपञ्जरभेदकः दशबाहुलोर्कपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। ॐ इति श्री आञ्जनेयाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।